सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मुगलसाम्राज्यशासनकाले प्रवृत्ता घटना एषा। महाराष्ट्रप्रदेशे पेशवाजनैः, उत्तरस्यां शीखजनैः, दक्षिणस्यां निझामेन, हैदरालिना च सह मोगलानां घर्षणं प्रारब्धम्। तदवसरे जोधपुरसाम्राज्ये राजा रामसिंहः आधिपत्यं वहन् आसीत्। अथैकदा रामसिंहस्य पितृव्येण भक्तसिंहेन जोधपुरराज्यं प्रति आक्रमणं विहितम्। अतः रामसिंहेन साहाय्यार्थं जयपुरनृपः ईश्वरसिंहः, महाराष्ट्रनृपः खाण्डेरावहोल्करश्च याचितौ। त्वरितमेव ताभ्यां सैन्यं प्रेषितम्। भक्तसिंहेन कथमपि ज्ञातम् अन्यसैन्यं साहाय्यार्थं समागच्छति इति। अतः तेन दिल्लीसम्राट् अहमदशाहः साहाय्यार्थं प्रार्थितः। अहमदशाहः चिन्तितवान् यत् राजपूतनृपाः परस्परं कलहायमानाः दृश्यन्ते यत् तत्तु अस्मल्लाभाय एव भवति। अतः तेन झटिति सैन्यं प्रेषितम्। रामसिंहनृपेण अहमदशाह व्यतिकरः कथमपि ज्ञातः। अतः तेन चातुर्यपूर्णा नूतना काचित् योजना विरचिता। स्वस्य केचित् सैनिकाः जयपुर-जोधपुर-पर्वतमालां प्रति प्रेषिताः। गूढपर्वतभागेषु निलीय समागच्छत् अहमदशाह सैन्यम् उपरिष्टादेव बाणवृष्ट्या अवरुद्धं तेन। भक्तसिंहनृपं विजित्य रामसिंहनृपोऽपि त्वरितं तत्र समागतः। तेन महता शौर्येण मोगलैः सह युद्धं विहितम्। अन्ते भीतं मोगलसैन्यं तत्स्थानात् पलायनम् अकरोत्। पलायमानाः मोगलसैनिकाः पिपासपीडिताः आसन्। तेषां पटमण्डपेषु बिन्दुमात्रमपि जलं न आसीत्। पिपासपीडिताः ते अनतिदूरे विद्यमानस्य तडागस्य समीपं गताः। तावता अश्वारूढाः रामसिंहसैनिकाः तत्र समागताः। कथमपि इमे जलं न पिबेयुः इति विचिन्त्य तान् परितः स्थित्वा तेषां जलपानं निवारितवन्तः ते। दूरस्थेन रामसिंहेन इदं दृष्टम्। तेन चिन्तितम्, जलपाने विघ्नकरणं न युक्तं, न वा भारतीयसंस्कृत्यनुकूलमिदं कार्यम् इति। अतः सः त्वरितं समागत्य उच्चैः आदिष्टवान्, मुञ्चत इमान्, इमे निशस्त्राः, निस्सहायाः, दीनवदनाः, पिपासाबाधिताश्च जलपानाय प्रतिगमनाय च अनुमन्यताम् इति। ततश्च मोगलसैनिकाः जलं पीत्वा रामसिंहस्य औदार्यगुणेन आवर्जिताः सन्तः तं प्रशंसन्तः स्वस्थानं प्रतिगताः।